व्रतं सम्पत्करं शुभं भक्तानामिष्टदातारं सर्वमङ्गलकारकं एकदन्तं शूर्पकर्णं गजवक्त्रं चतुर्भुजं आशाङ्कुशधरं देवं ध्यायेत् सिद्धिविनायकं ध्यायेत् गजाननं देवं भक्तकाञ्चनसन्निधं चतुर्भुजं महाकायं सर्वाभरणभूषितं सिंहासनं देव गणेश प्रतिगृह्यताम् नवरत्न सिंहासनं समर्पयामि पूर्वादलानि च 21 संख्याकानि ग्रहाणगणनायका उपकरणाय नमः कर्णौ पूजयामि बालचन्द्राय नमः बालं पूजयामि नागाभरणाय नमः नासिकां पूजयामि शूलोत्तमः बिल्वपत्रं समर्पयामि विरदानुनाय नमः पूर्वायुग्मं समर्पयामि गणपतये नमः करवीरपुष्पं समर्पयामि उच्छिष्टगणपतये नमः कुन्दपुष्पं समर्पयामि विभवक्त्राय नमः पूर्वायुग्मं समर्पयामि मूषिकवाहनाय नमः पूर्वायुग्मं समर्पयामि लम्बोदराय नमः महाकायाय नमः बलिने नमः मूषिकवाहनाय नमः भाषाङ्कुशाय नमः कपिलाय नमः बालचन्द्राय नमः साध्यं त्रिवर्ति संयुक्तं वन्ययायोगितं मया ग्रहाणमङ्गलं जीवं महागणपतये नमः ब्रह्मणः
कर्पूर नीराजनं सुन्दरितयामि आदमनेयं समस्तयामि रक्तां कारयामि ओम सराः यावामायनं वेदा आयनवान् भवते चन्द्रमावान् आयनवान् भवते यश्चन्द्रमसायनं वेदा आयनवान् भवते आपो वै चन्द्रमसायनं आयनवान् भवते एवं वेदा यावामायनं वेदा आयनवान् भवते नक्षत्राणामायनं आयनवान् भवते नक्षत्राणामायनं वेदा आयनवान् भवते आपो वै नक्षत्राणामायनं आयनवान् भवते एवं वेदा यावामायनं वेदा आयनवान् भवते पञ्चयावामायनं आयनवान् भवते पञ्चदशायनं वेदा आयनवान् भवते आपो वै पञ्चदशायनं आयनवान् भवते एवं वेदा यावामायनं वेदा आयनवान् भवते संवत्सरावामायनं आयनवान् भवते संवत्सरस्यायनं वेदा आयनवान् भवते आपो वै संवत्सरस्यायनं